सदमितवाहवामहे नमो हिरण्यबाहवे सेनान्यै दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्पिञ्जराय त्विखेमदे पथेनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिनेन्दानां पतये नमो नमो भवस्य हेत्यै जगदां पतये नमो नमो रुद्रायाददायिने क्षेत्राणां पतये नमो नमः सूताया हन्त्यै भराणां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्ष्याणां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तेनां पतये नमो नमः कृष्णाय तया धावते सद्वनां पतये नमो नमः सहमानायनेऽभ्याधिनाभ्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्थेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्जते परिवञ्जते स्थायूनां पतये नमो नमो निखङ्गिणा इखुधिमते तस्कराणां पतये नमो नमः श्रीकायभ्यो जिगाघुसतिभ्यो मिश्रणतां पतये नमो नमः सेमतिभ्यो नक्तञ्चरद्भ्यो विक्रन्थानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इघोमतिभ्यो धन्वायभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयस्यभ्यो शतभ्यश्च वो नमो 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 विश्रेषद्भ्यो विद्यद्भ्यश्च वो नमो नमः सपद्भ्यः धराग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमो सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आभ्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रघ्नुहतेभ्यश्च वो नमः नमो गणेभ्यो गणपतेभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथेभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रेभ्यः संग्रहीत्रेभ्यश्च वो नमो नमः महद्भ्यो अर्भगेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमः नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः।